मण्डलम् विषमालङ्कारस्य प्रतिद्वन्द्वितया समालङ्कारः अत्र इदानीं निरूप्यते। अयं समालङ्कारोऽपि त्रिविधः वर्तते। अनुरूपवर्णनरूपः, स्वरूपकार्य उत्पत्तिरूपः, विनानिष्टम् इष्ट अवाप्तिरूपश्च इति त्रिविधः अयम् अलङ्कारः। समं स्याद् वर्णनं यत्र द्वयोरप्यनुरूपयोः, यत्र अनुरूपयोः द्वयोः वर्णनं क्रियते तत्र समालङ्कारः। एवञ्च अनुरूपयोः द्वयोः द्वयोः पदार्थयोः सम्बन्धः वर्ण्यते तत्र प्रथमं समालङ्कारः। कुत्र हारेण स्वानुरूपं सद्म कुचमण्डलं कृतम्। अत्र हारेण कुचमण्डलं स्वस्य अनुरूपं सद्म कृतम् इत्यत्र अनुरूपयोः हारकुचमण्डलयोः सम्बन्धवर्णनात् अत्र समालङ्कारः। अर्थात् हारः अतीव दीर्घः आसीत्, एवञ्च सौन्दर्यं हारे वर्तते, तद्वदेव कुचमण्डलेपि सौन्दर्यं वर्तते। एवञ्च सुन्दरयोः कुचमण्डलहारयोः सम्बन्धः अत्र निरूपितः वर्तते इति दृष्ट्या अत्र समालङ्कारः। अनुरूपयोः सुन्दरयोः द्वयोरपि अत्र वर्णनं कृतम्, अतः समालङ्कारः इत्युच्यते। Where a connection between two or more befitting things is described, it is the first variety of samalankara. The necklace made the circular region of the breasts its worthy habitation. Now this is the example. Connection between two befitting things, that means Sundarayoho Padarthayoho Dvayoho. The one is necklace and another one is breast, is described, and hence it is Samalankara. Samam, that means equal, quite the opposite of Vishama. So it is also of three kinds, of which this is the first one. प्रथमस्य अपरम उदाहरणम् इदानीं कौमुदीव तुहिनांशुमण्डलं जाह्नवीव शशिखण्डमण्डनं पश्य कीर्तिरनुरूपमाश्रित त्वां विभाति नरसिंहभूपते। नरसिंहभूपतिः इति राजा आसीत्। तादृश राजानम् उद्दिश्य इदानीम् उपवर्ण्यते। हे नरसिंहभूपते इति उच्यते। हे नरसिंहभूपते त्वां पश्य, पश्यतु भवान्, कीर्तिः त्वाम् इदानीम् आश्रिता। त्वाम् आश्रित्य इयं कीर्तिः विभाति, अत्यन्तं शोभाम् इयं कीर्तिः प्राप्ता वर्तते। कुतः? कीर्तिः वर्तते, कीर्तिः प्रशस्ततरा वर्तते, प्रशस्ततरा वर्तते कीर्तिः। अयं राजोऽपि अत्यन्तं प्रशस्तः, अतः प्रशस्तयोः कीर्ति राज्ञोः सम्बन्धवर्णनात् अत्र समालङ्कारः। एवमेव जाह्नवीव शशिखण्डमण्डलं कौमुदीव तुहिनांशमण्डलं। कौमुदी वर्तते, कौमुदी नाम चन्द्रिका, कौमुदी ज्योत्स्ना प्रसादस्तु प्रसन्नता इति अमरः। कौमुदी नाम किं? चन्द्रिका। चन्द्रिका नाम पूर्णिमायां यः चन्द्रस्य प्रकाशः भवति, सा प्रकाशा कौमुदी भवति।
तुहिनांशुमण्डलं तुहिनांशुः चन्द्रः चन्द्रमण्डले चन्द्रिका वर्तते एवञ्च चन्द्रिका अत्यन्तं प्रशस्ततरा भवति एवं चन्द्रोऽपि अत्यन्तं प्रशस्तः अतः तयोः अत्र सम्बन्धः उपवर्णितः इति कृत्वा समालङ्कारः अर्थात् अनुरूपयोः प्रशस्तयोः पदार्थयोः द्वयोः सम्बन्धः अत्र वर्णितो वर्तते अतः अत्र समालङ्कारः तदेव जाह्नवीव शशिखण्डमण्डनं जाह्नवी वर्तते शशिखण्डमण्डनं शशि कः चन्द्रः तस्य खण्डनं नाम किं चन्द्रस्य अर्धभागः अर्धभागः कुत्र वर्तते शिवस्य मस्तकस्य उपरि वर्तते एवञ्च अलङ्काररूपेण शिवस्य मस्तकस्य उपरि चन्द्रस्य खण्डः वर्तते भाति अयं चन्द्रखण्डः अत्यन्तं सुन्दरं भाति अतः अयं चन्द्रखण्डोऽपि अत्यन्तं प्रशस्तः तद्वदेव तस्मिन्नेव शिरसि गङ्गापि वर्तते गङ्गापि अत्यन्तं पुण्यतमा प्रशस्ता वर्तते एवञ्च प्रशस्तयोः गङ्गा तथा चन्द्रखण्डस्य सम्बन्धः एकस्मिन् स्थाने वर्तमानत्वम् एवञ्च अनयोः पदार्थयोः समानाधिकरण्यरूपसम्बन्धः अत्र प्रतिपादितो वर्तते अतः सर्वत्रापि तथैव समानाधिकरण्यसम्बन्धः समानाधिकरणवृत्तित्वम् एकाधिकरणवृत्तित्वं तादृशसम्बन्धः अत्र वर्णितो वर्तते अतः अत्र समालङ्कारः इति उच्यते अनन्तरं द्वितीयं समालङ्कारः द्वितीयसमालङ्कारः कुत्र स्वरूपकार्योत्पत्तिरूपः एकेन कारणेन स्वरूपस्य अपरस्य कार्यस्य उत्पत्तिः यत्र उपवर्ण्यते तत्र स्वरूपकार्योत्पत्तिरूपः द्वितीयः समालङ्कारः सारूप्यमपि कार्यस्य कारणेन समं विदुः कार्यस्य कारणेन यदि सारूप्यं भवति समानरूपत्वं यदि उपवर्ण्यते तर्हि द्वितीयः समालङ्कारः तदेव उच्यते कार्यस्य कारणेन सारूप्यं सारूप्यं नाम किं सादृश्यं सादृश्यं नाम किं सादृश्यम् उच्यते इति चेत् समानगुणवत्वं कार्ये यद् योऽयं गुणः उपवर्ण्यते स एव गुणः कारणेऽपि वर्तते एवञ्च कारणात् यत् कार्यं समुत्पन्नं तस्मिन् कार्ये कारणगतरूपाणि कारणगतगुणाः कार्येऽपि यदि अनुवर्तते गुणाः यदि अन्वर्तन्ते तर्हि द्वितीयं समालङ्कारः इति वदन्ति तत्त्वज्ञाः अत्र उदाहरणं किं नीचप्रवणता लक्ष्मी जलजायाः तव उचिता नीचप्रवणता लक्ष्मी जलजायाः तव उचिता अत्र उच्यते लक्ष्मीः लक्ष्म्यौ लक्ष्म्यः अतः हे लक्ष्मी इति संबोधनं हे लक्ष्मी इति उच्यते जलातु जाता जलजा जलजा जलजं किं कमलं जलजा इत्यपि वक्तुं शक्यते जलातु जातायाः तव नीचप्रवणता निकृष्टानुसरणशीलत्वम् उचिता इति उच्यते अत्र किम् उच्यते नाम येषां समीपे विद्या वर्तते येषां समीपे शीलं वर्तते यस्य पुरुषस्य समीपे सद्गुणाः वर्तन्ते विद्वत्ता वर्तते परन्तु धनं नास्ति लक्ष्मीः तत्र न वसति यत्र सरस्वती वसति तत्र लक्ष्मीः न वसति
कुतः एवं सञ्जातम् इति अत्र उच्यते। कुतः इति चेत् लक्ष्मीः जलात् जाता, अर्थात् जलात् जाता, समुद्रात् समुत्पन्ना किल इयं लक्ष्मीः। यदा समुद्रस्य मथनम् अभूत् तदानीं समुद्रात् समुत्पन्ना इयं लक्ष्मीः। समुद्रः कुत्र वर्तते? नीचे वर्तते, अर्थात् अधोभागे समुद्रः वर्तते। एवञ्च नीचसम्बन्धवत्वं लक्ष्म्याः पूर्वमेव वर्तते, अर्थात् अधोभागे समुद्रः वर्तते, तत्रैव समुत्पन्ना इयं लक्ष्मीः। अतः लक्ष्म्याः नीचपुरुषाणां दुष्टपुरुषाणां समीपे एव गन्तुं बहु इच्छा भवति। अतः ये अयोग्याः सन्ति तेषां समीपे अतीव धनं भवति, ये योग्याः सन्ति तेषां समीपे धनं न भवति। एवञ्च नीचप्रवणत्वं, नीचजनपुरुषेषु आसक्तिः लक्ष्म्याः सञ्जाता। कुतः इति चेत् लक्ष्मीः जलजा, सा जलात् जाता, सा जलजा वर्तते, जले समुत्पन्ना, समुद्रे मथनकाले समुत्पन्ना वर्तते। अतः नीचपुरुषाणां कृते लक्ष्मीः गच्छति। अतः एवं कारणे, कारणं किं? कारणे यः गुणः वर्तते नीचप्रवणत्वं, कार्येपि तदेव वर्तते इति अत्र समालङ्कारः उच्यते। अत्र नीचः नाम निकृष्टप्रदेशः इत्यर्थः। नीचे समुत्पन्ना इयं लक्ष्मीः इत्यस्य अर्थः कः? नीचः नाम निकृष्टदेशः इत्यर्थः। एवञ्च अपरः अर्थः कः? नीचः इत्यस्य निकृष्टजनः इति अपरः अर्थः। एवञ्च अर्थद्वयं स्वीकृत्य नीचप्रवणत्वरूप सादृश्यम् उभयत्र वर्तते इति अत्र वर्णनात् अत्र द्वितीयसमालङ्कारः। एवञ्च तदेव उच्यते, where the quality of the cause is described in the effect produced. It is the second variety of Samalankara. O Lakshmi, it is only proper that you should resort to Nicha, low person, low place, being born of water, because you took birth in water. Now, this is the example. Here, the quality of resorting to the low, which is found in water, the cause, is described in the effect also. Ataha, effect Lakshmi. So, here, the second variety of Samalankara is produced, is explained. द्वितीय समस्या अपरम उदाहरणं दीयते इदानीं। दवदहनादुत्पन्नो धूमो घनताम् अवाप्य वर्षैः तम् यच्छमयति तद्युक्तं सोऽपि हि दवमेव निर्दहति। दवदहनात् उत्पन्नः धूमः घनतापम् अवाप्य वर्षैः तं यत् शमयति, यच्छमयति इति वर्तते। अतः यत् शमयति तद्युक्तं सोऽपि हि दवमेव निर्दहति इति। अर्थात् दवदहनादुत्पन्नः धूमः स्वजनकं दवदहनं शमयति इति यत् तद्युक्तं, यतः
दवदहनोऽपि स्वजनकं दवं शमयति। दवदहनोऽपि स्वजनकं दवं शमयति इति कार्यकारणयोः दवाग्नि तद्धूमयोः गुणसारूप्यवर्णनात् अत्र समालङ्कारः इत्युच्यते। ज्ञातं वा? हरये नमः। न ज्ञातं? एतत् अन्तिमं न ज्ञातं। न ज्ञातम्। एतत् अत्र किमुच्यते, धावाग्निः नाम कानने अरण्ये यः अग्निः भवति सः अग्निः दवाग्निः, दवदहनः इति उच्यते। तेन किं भवति? अत्यन्तं धूमः आकाशप्रदेशं प्रति गच्छति। अनन्तरं सः धूमः किं भवति? धूमः मेघरूपतां गच्छति। मेघः मेघरूपतां गच्छति। मेघरूपेण स एव धूमः मेघरूपेण परिणमति। अनन्तरं किं करोति? वर्षति मेघः। वृष्ट्या किं भवति? दवः यः समुत्पन्नः, अर्थात् कानने यः अग्निः समुत्पन्नः, सः अग्निः नश्यति। एवञ्च दवदहननाशकः कः? यः दवदहनात् समुत्पन्नः मेघः, स एव मेघः दवदहनं नाशयति। तदेव उच्यते, दवदहनादुत्पन्नः धूमः स्वजनकं दवदहनमेव शमयति, नाशं करोति इति यत् तद्युक्तं तत् समीचीनं वर्तते। यतः दवदहनोऽपि स्वजनकं दवं शमयति। दवदहनः किं करोति? दवदहनः नाम वनाग्निः। वनाग्निः समीचीनं। वनाग्निः किं करोति? दवं शमयति। एकनिमेषः। हरये नमः। किं ज्ञातं वा तत्? आमाम्, इदानीं ज्ञातम् आचार्य। नैव ज्ञातं। नैव? अस्तु। अतः मम एव न ज्ञातं, कथं ज्ञायते तव इदानीं? यद्यपि एवम् अर्थः, दवाग्निः वर्तते। दवाग्निः नाम अरण्ये समुत्पन्नः अग्निः। ओके। एवञ्च दवः नाम किम्? दवः नाम काननम् इत्यपि वर्तते। दवाग्निः इत्यस्य अग्निः किं करोति? काननं नाशयति। एवञ्च दवाग्नौ कः गुणः वर्तते? कानननाशकत्वं।
ज्ञातं वा? कानन कानननाशकत्वम् एवञ्च दवाग्निमध्ये नाशकत्वगुणः वर्तते। एवञ्च दवाग्निना किं भवति? धूमः समुत्पन्नो भवति, धूमः जायते। एवञ्च धूमेपि नाशकत्वं गुणः वर्तते। किं नाशयति धूमः? मेघरूपेण परिणमय्य अनन्तरं जलं वृष्टिरूपेण तत्रैव निक्षिप्य दवदहनं नाशयति। अतः नाशकत्वरूपगुणः दवदहने वर्तते। एवञ्च कारणं किं? दवदहनं। दवदहनेन किल धूमः समुत्पन्नः, धूमेन किल मेघः समुत्पन्नः। एवञ्च नाशकत्वगुणं कारणे वर्तते, स एव नाशकत्वगुणं मेघेपि आगतं, धूमेपि आगतं। एवञ्च धूमः किं करोति? स्वजनकं दवदहनमेव पुनः नाशयति। इति अत्र नाशकत्वरूपगुणः उभयत्र समानम्। एवञ्च नाशकत्वगुणेन दवदहनस्य धूमस्य च सारूप्यं वर्तते। धूमः कार्यं, दवदहनं कारणम्। एवञ्च कारणकार्योर्मध्ये नाशकत्वं रूपगुणः स्वरूपः गुणः। एवञ्च तयोर्मध्ये सादृश्यं सारूप्यं वर्तते। केन धर्मेण सादृश्यं? नाशकत्वगुणेन। इदानीं ज्ञातं वा? न जानामि। अहं चिन्तयामि ज्ञातमिति, किन्तु समीचीनं समीचीनम्, एतत् समीचीनम्, इदानीं ज्ञातं। नैव अर्थः ज्ञातः पूर्वं। किमिति अर्थः ज्ञातः? मेघः मेघरूपेण, धूमः मेघरूपेण परिणम्य अनन्तरं दवदहनं नाशयति, एतत् ज्ञातं। परन्तु नाशकत्वगुणः तत्र धूमे वर्तते, परन्तु दवदहने नाशकत्वं वर्तते वा न वा तद् ज्ञातव्यं। यतः कारणं किल दवदहनं। तत्रापि नाशकत्वं किं नाशयति? दहनः, अग्निः दवं नाशयति। दवं नाम किं? काननम्। एवञ्च काननं नाशयति दवाग्निः। एवञ्च दवाग्निना समुत्पन्नः धूमः दवाग्निं नाशयति। इति उभयत्रापि नाशकत्वरूपगुणः उपवर्णितः। एवञ्च कारणे यः गुणः वर्तते स एव कार्येपि समागतः वर्तते, अतः सारूप्यं वर्तते इति दृष्ट्या अत्र समालङ्कारः। हे पद्मावती, एतत् अत्यन्तं समीचीनं वर्तते, समीचीनं, यतः अतीव बुद्धिमान्। तृतीयसमालङ्कारः विनानष्टञ्च यत्तत्सिद्धिः यदर्थं कर्तुरुद्यमः युक्तो वारणलाभोऽयं स्यालते वारणार्थिनः इति उक्तम्। तृतीयं समालङ्कारः यदर्थं यत्कार्यसिद्ध्यर्थं कर्तुः उद्यमः तस्य कार्यस्य यदि अनिष्टं विना सिद्धिः तत्तृतीयं समम् इति उच्यते। अर्थात् यत्कार्यसिद्ध्यर्थं कश्चित् कर्ता वर्तते, तस्य सः आलोचयति किञ्चित् कार्यं करणीयं मया इति आलोच्य किञ्चित् कार्यं सः उत्पादयति। कः? कर्ता। एवञ्च तत्र किमपि अनिष्टं भवति वा? नैव। अनिष्टं विना तस्य कार्यसिद्धिः समुत्पन्ना, अतः तत्र समालङ्कारः इति उच्यते। अर्थात् यत्कार्यसिद्ध्यर्थं कर्तुः प्रयत्नः कृतः तस्य कार्यस्य यदि अनिष्टं विना यदि सिद्धिर्भवति कार्यं, तर्हि तृतीयसमालङ्कारः इदानीम् उच्यते। हे स्याल, हे स्याल इति उक्तं। वारणार्थिनः गजार्थिनः ते अयं वारणलाभः राजपुरुषैः निवारणस्य लाभः युक्तः इत्यत्र वारणस्य श्लेषमूलक अभेद अध्यवसानेन
इष्टस्य वारणस्य इष्टस्य अनायासेन लाभवर्णनात् तृतीयं समालङ्कारः। अत्र अतीव समीचीनं वर्तते पद्मावती। अत्रापि पश्यतु। अर्थात् अर्थात् कश्चित् कर्ता वर्तते, कश्चन पुरुषः वर्तते। सः किं कृतवान्? राजभवनं प्रति गतः। कुतः गतवान् राजभवनं प्रति? मम एकः गजः आवश्यकः। किम्? एकः गजः आवश्यकः इति वारणार्थम् इत्यस्य अर्थः कः? वारणं नाम किं? गजः। वारणं नाम किं? गजः। एवञ्च वारणार्थं सः राजभवनं प्रति गतवान् कश्चित् पुरुषः। वारणं लब्धं वा? लब्धं। लब्धं वा? लब्धं। अनिष्टं विना वारणं लब्धं। वारणं लब्धं नाम गजः नैव लब्धः। यः कोऽपि तं पुरुषं प्रति गजं न दत्तवन्तः ते वारणं कृतवन्तः। वारणं नाम कुत्र गच्छति? किमर्थम् अत्र आगतवान् अस्ति? गच्छ इति वारणं नाम प्रतिबन्धः इत्यर्थः। निवारणम् इत्यर्थः। निवारयति इति वर्तते किल? वारणं नाम निवारणम्। एवञ्च द्वारपालकैः राजभवन अन्तःपुरं राजभवन अन्तः प्रवेष्टुं तस्य अवकाशमेव न दत्तवन्तः। सः पुरुषः निवारितः। एवञ्च वारणार्थं गजार्थं गतस्य पुरुषस्य वारणमेव लब्धं, निवारणमेव लब्धम् इति अन्येन सोपहासम् उच्यते। उपहासपूर्वकम् अपहासपूर्वकम् उच्यते। एनं पश्यन्तु, वारणार्थं गतवान् राजभवनं प्रति। यः यदर्थं गतवान् तदुपलब्धं, तस्य वारणमेव उपलब्धम्। अर्थात् द्वारपालकैः सम्यक् निवारितः, अत्र आगतः पश्यन्तु इति उपहासं कृतवन्तः। ज्ञातं वा पद्मावते? एवञ्च अत्र वारणशब्दस्य अर्थद्वयम्। श्लेषः एकः अर्थः गजः इति, अपरः अर्थः वारणं नाम निवारणम् इति अर्थः। गमनप्रतिबन्धः निवारणम् इति अपरः अर्थः। एवञ्च अनिष्टं किमपि सम्भूतं वा? नैव। अनिष्टसिद्धं विना वारणार्थं गतवान्, वारणं लब्धम् इति अत्र उच्यते। अतः अत्र कः अलङ्कारः? तृतीयसमालङ्कारः। विनानिष्टं च तत्सिद्धिः यदर्थं कर्तुरुद्यमः युक्तो वारणलाभोऽयं स्याला ते वारणार्थिनः। हे स्याला इति स्यालः गीतायाम् उक्तं किल? स्याला सम्बन्धिनस्तथा। द्रोणाचार्यं प्रति अयं दुर्योधनः वदति, पश्येतां पाण्डुपुत्राणाम् आचार्य where the desired thing is obtained easily without any undesirable happening. It is the third variety of Samalankara. Dear brother-in-law, it is quite proper that you got Varana. Varanartham gatavan, labdam. Varanam was seeking Varana. That means elephant. No, this is the example. Here it is easily obtained, and hence this is Samalankara.
These words are addressed to one who went to the king with the idea of begging for an elephant, but was stopped at the palace gate by the gatekeeper. अत्युत्तमम्. अत्युत्तमं वर्तते, अत्युत्तमं वर्तते. अत्र विनानिष्टम् इत्यस्य कृत्यं किम्? वारणार्थं गतवान्, वारणम् उपलब्धम्. विनानिष्टम् इति कुतः? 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 नैव, अत्र इदानीं विनानिष्टं च तत्सिद्धिः यदर्थं कर्तुरुद्यमः इति वर्तते. कर्तुः यदर्थं प्रति प्रयत्नः कृतः तद्वस्तु प्राप्तम् इत्येव वक्तव्यं भवति. यदर्थं गतवान्? गजार्थं गतवान्, वारणार्थं गतवान्, वारणम् उपलब्धं. तस्य वारणम् उपलब्धं नाम किम्? अर्थद्वयं, निवारणम् उपलब्धम् इत्यर्थः. अत्र विना अनिष्टम् इति कुतः लिख्यते? अनिष्टं विना इति तस्य अनिष्टमेव किल. इदानीं तत्र द गेट कीपर्स आर व्हाट दे हैव डन इन द पैलेस गेट. द गेट कीपर स्टॉप्ड हिम, वारणं कृतवन्तः. एवञ्च तस्य इष्टं यत् वारणम् आसीत् तदुपलब्धं वा न उपलब्धं? न उपलब्धं, परन्तु उपलब्धम् इति उच्यते. वारणम् उपलब्धं किल, वारणार्थं गतवान्, वारणम् उपलब्धम्. अर्थद्वयं स्वीकृत्य, अतः अत्र उच्यते वारणार्थम् इति उक्तं किल, तदेव उपलब्धम्, अतः तस्य अनिष्टं किमपि न इति विनानिष्टम् इति अत्र उच्यते. तृतीयसमालङ्कारस्य अपरम् उदाहरणम् उच्चैर्गजैरटनमर्तयमानमानः एव त्वामाश्रयन्निह चिरात् उषितोऽस्मि राजन् उच्चाटनं त्वमपि लम्बयसे तदेव मामद्य नैम विफला महतां मे सेवा. एतदपि अत्यन्तं समीचीनं वर्तते. अत्र राज्ञः समीपम् आगत्य कश्चन कविः राजानम् उद्दिश्य इदानीम् एवं वदति, मम उच्चैः गजैः अटनम् अर्थयमानः. उच्चैः गजैः, उत्कृष्टैः उन्नतैः उन्नतानां गजानाम् उपरि अहं स्थित्वा नगरपर्यटनम् अहं करोमि, अटनं करोमि, तदर्थं व्यवस्थां करोतु इति कश्चित् पुरुषः राजसभाम् आगत्य राजानं प्रति उवाच. तदानीं राज्ञः अतीव कोपसञ्जातः. यः कोऽपि पुरुषः मां प्रति आगत्य मां प्रति उच्च गजस्य उपरि मां स्थापयित्वा नगरप्रदक्षिणम् अटनं कर्तव्यम् इति अयं पुरुषः वदति, कः दर्पः वर्तते अस्य इति मत्वा राजः किं कृतवान्? शीघ्रमेव तस्य उच्चाटनं कृतवान्. किं कृतवान्? उच्चाटनं कृतवान्. उच्चाटनं नाम किं? निष्कासनं. तेन किं प्रार्थितम्? उच्चाटनमेव प्रार्थितम्. उच्चैः अटनं प्रार्थितम्. उच्चैः गजैः उपरि अटनं, अटनं नाम सञ्चरणं तेन प्रार्थितं. राजः किं कृतवान्? उच्चाटनमेव कृतवान् तं प्रति. ज्ञातं वा? तदेव उच्यते उच्चैर्गजैरटनमर्तयमानः एव त्वाम् आश्रयन्निह चिरात् उषितोऽस्मि राजन्. उच्चैः गजैः उपरि स्थित्वा अटनं
मम आवश्यकम् इति भावयन् अहं बहुकालात् अत्रैव राजभवने उषितोऽस्मि, अत्रैव वासं कृतोऽस्मि अहम् इति राजानं प्रति उवाच कश्चित् पुरुषः, यः कश्चित् पुरुषः आगत्य। उच्चाटनं त्वमपि लम्बयसे तदेव मामद्य नैव विफला महतां हि सेवा। तदेव उच्यते उच्चैः गजैः अटनम् अर्थात् दूरनिरसनं लम्बयसे अर्थात् प्रापयसि इति अनायासेन इष्टसिद्धेः वर्णनात् समालङ्कारः। अत्र उच्चाटनशब्दस्य श्लेषेण दूरनिरसनरूप अर्थान्तरस्फुरणेन निन्दा गम्यते। उच्चाटनं कृतवन्तः इति निन्दा अत्र गम्यते। हरे नमः। श्रीकृष्णार्पणमस्तु। अभूत् किल एकः अलङ्कारः समाप्तः, तत्रापि भेदत्रयमासीत् किल। अनन्तरं विचित्रालङ्कारः नेक्स्ट्। अतीव किञ्चिदिव अवशिष्टमस्ति। आमां हम्म। किञ्चित् अवशिष्टम्। अत अनन्तरं दश अलङ्काराः सन्ति। आम् आम्, दश अलङ्कारं कुर्मः। हरये नमः।